अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां मनस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयो तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्यचन्द्रमसो तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजः सदाशिवसुतः शान्तः काश्यां गङ्गाधरः कविः सर्वतीर्थवरां देवीं स्तौति श्रीमणिकर्णिकां शिवाध्यादेव सङ्घाश्च सनकाध्या महर्षयुः ते सर्वे स्नातुमायान्ति मध्याह्ने मणिकर्णिकां दानावगाह सुरपूजनतर्पणादि यस्यामनन्तफलदं भवति प्रसङ्गात् भक्त्या कृतं यदि स एव जगत्पुनाति सा मे सदा शिवकरी मणिकर्णिकास्तु।